सजताvndा विद्यासि तव दक्ष ब्रह्मासि वमनायो विद्याय कयोसि सर्व जनतन फलो धारते सर्व जगत् वसिष्ठति सर्व जनतनै लयमेशति सर्व जनतनै प्रतिते तव भूमि आपो नरो नीरो न

रूपम् अकारो मदवरूपम् अनुस्वारस्वायतरूपम् विन्दूतररूपम् नागसन्धानी शैषा गणेश पिता गणकर्षिचुरकाली सन्धा गणपती देवता नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदती प्रचोदयात् एकदन्तम् चतुर्हस्तम् आशानुकुशधारिणम् दद च वरदम् हस्ते विना नमो गणपते नमः प्रथमपते नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्ते नमो नमः ॐ नमस्ते गणपते त्वमेव प्रत्यक्षम् त्वमसि दत्ताऽसि त्वमेव केवलम् भर्ता असि त्वमेव सर्वकल्वित्वम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् ऋतुम् वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचादमवशिष्यम् Aua pasia tata, aua puesta tata, aua tata, aua tata, aua tata, aua tata, tata.

शक्तिः प्रपद्। स्वायुनि नतेयन्ति निते। सम ब्रह्मा स विष्णुः स रुद्रः स इन्द्रः स अग्निः स वायुः स सूर्यः स चन्द्रमाः स ब्रह्मा मूलश्वरो। द्रादि पुरः उच्चाय वर्णादि तदनन्तरं अनुस्वार परतराः अये नुलसीसं अनुस्वरूपं स्वरूपम् तगार सदारपूर्णरूपम् अकारो मध्यरूपम् अनुस्वायुष्वायन्तरूपम् विन्दुरुतरूपम् आगसन्दानम् सहिता सन्ति शैषा गणेशविद्या गणकरुषिः निचुतगायती छन्दः गणपती देवता ॐ गम् गर्ण, गणपते नमः एकदन्ताय विद्महे

ृष्ट्यावरः राजपथले गणपतये नमः प्रथमपतये नमस्ते अस्तु लम्बोदराय एकदन्थाय विघ्ननाशिने शिवसूताय श्रीवरदमूर्ते नमो नमः

इदम पश्यावे शिरामदेयम् यो यद्युही मोहात्सति सभागिया न भवति सहस्रवत्तनायम्यम कामोति सतमनेन साधयेते अनेन गणपति अभिषिक्षितो सभामि भवती चततु